कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीमद्भागवते द्वादशस्कन्धः अथ द्वादशोऽध्यायः। श्रीसूत उवाच नमो धर्माय महते नमः कृष्णाय वेधसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वक्ष्य सनातनान्। एतद्वः कथितं विप्रा विष्णुश्चरितमद्भुतम् भवद्भिर्यदहं पृष्टो नराणां पुरुषोचितम्। अत्र संकीर्तितः साक्षात् सर्वपापहरो हरि नारायणो ऋषिकेशो भगवान् सात्वतां पतिः। अत्र ब्रह्म परं गुह्यं जगतः प्रभवाप्ययम् ज्ञानं च तदुपाख्यानं प्रोक्तं विज्ञानसंयुतम्। भक्तियोगः समाख्यातो वैराग्यं च तदाश्रयम् पारीक्षितमुपाख्यानं नारदाख्यानमेव च। प्रायोपवेशो राजर्षेर्विप्रशापात् परीक्षितः शूकस्य ब्रह्मर्षभस्य संवादस्य परीक्षितः। योगधारणयोत्क्रान्ते संवादो नारदाजयो अवतारानुगीतं च सर्गप्राधानिकोऽग्रतः। विदुरोद्धवसंवादः क्षेत्रे मैत्रेययोस्ततः पुराणसंहिता प्रश्नो महापुरुषसंस्थितिः। ततः प्राकृतिकः सर्ग सप्त वैकृतिकाश्रये ततो ब्रह्मांड संभूतिर्वैराजः पुरुषो यतः। कालस्य स्थूल सूक्ष्मस्य गति पद्मसमुद्भव भुव उद्धरणिम्भोदेर्हिरण्याक्षे वदो यथा। ऊर्ध्वोत्तिर्यगवाक्सर्गो रुद्रसर्गस्तथैव च अर्धनारी नरस्याथ यतः स्वायंभुवो मनुः। शतरूपा च या स्त्रीणामाद्या प्रकृतिरुत्तमा संतानो धर्मपत्नीनां कर्दमस्य प्रजापतेः। अवतारो भगवतः कपिलस्य महात्मनः देवहूत्याश्च संवादः कपिलेन च धीमता। नवब्रह्मसमुत्पत्तेर्दक्ष यज्ञविनाशनम् ध्रुवस्य चरितं पश्चात् प्रीतो प्राचीनबर्हिषः। नारदस्य च संवादस्ततः प्रयव्रतं द्विजः नाभेस्ततोऽनुचारितं ऋषभस्य भरतस्य च। द्वीपवर्षसमुद्राणां
गिरिनद्यूपवर्णनम् ज्योतिश्चक्रस्य संस्थानं पातालनरकस्थिति दक्ष जन्म प्रचेतोभ्यस्तत्पुत्रीणां च सन्ततिः यतो देवासुरनरास्तिर्यङ्नगखगादयः त्वाष्ट्रस्य जन्मनिधनं पुत्रयश्चदितिर्द्विजः दैत्येश्वरस्य चरितं प्रह्लादस्य महात्मनः मन्वन्तरानुकथनं गजेन्द्रस्य विमोक्षणं मन्वन्तरावताराश्च विष्णुर्हयशिरादयः कौर्मं धन्वन्तरं मात्स्यं वामनं च जगत्पतेः क्षीरोदमथनं तद्वद् अमृतार्थदिवौकसाम् देवासुरमहायुद्धं राजवंशानुकीर्तनम् इक्ष्वाकु जन्म तद्वंशः सुद्युम्नस्य महात्मनः ईलोपाख्यानमत्रोक्तं तारोपाख्यानमेव च सूर्यवंशानुकथनं ससादाद्या नृगादयः सौकन्यं चाथ सर्यातेः ककुस्थस्य च धीमतः खट्वाङ्गस्य च मन्धातुः सौभरे सगरस्य च रामस्य कौसलेन्द्रस्य चरितं किल्बिषापहम् निमेरङ्गपरित्यागो जनकानां च सम्भवः रामस्य भार्गवेन्द्रस्य निक्षत्रकरणं भुवः ऐलस्य सोमवंशस्य ययातिर्नहुषस्य च दौश्यन्तेर्भरतस्यापि सन्तनोस्तत्सुतस्य च ययातेर्ज्येष्ठपुत्रस्य यदुर्वंशोऽनुकीर्तितः यत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वरः वसुदेवगृहे जन्म ततो वृद्धिश्च गोकुले तस्य कर्माण्यपाराणि कीर्तितान्यसुरद्विषः पूतना सुपयः पानं सकटोच्चाटनं शिशुः तृणावर्तस्य निष्पेषः तथैव बकवत्सयोः धेनुकस्य सह भ्रातु प्रलम्बस्य च संक्षयः गोपानां च परित्राणं दावाग्ने परिसर्पतः दमनं काल्यस्याहिर्महाहिर्नन्दमोक्षणम् व्रतचर्यातु कन्यानां यत्र तुष्टोच्युतो व्रतैः प्रसादो यज्ञपत्नीभ्यो विप्राणं चानुतापनम् गोवर्धनोद्धारणं च शक्रस्य सुरभिरथ यज्ञाभिषेकं कृष्णस्य स्त्रीभिः क्रीडा च रात्रिषु शङ्खचूडस्य दुर्बुद्धेर्वधोरिष्टस्य केशिनः अक्रूरागमनं पश्चात् प्रस्थानं रामकृष्णयोः ब्रजस्त्रीणां विलापश्च मथुरालोकनं ततः गजमुष्टिकचाणूर कंसादीनां च यो वदः
मृतस्यानयनं सूनो पुनः सान्दीपनिर्गुरो मथुरायां निवसता यदुचक्रस्य यत्प्रियं क्रीतमुद्धवरामाभ्यां युतेन हरिणा द्विजः जरासन्धसमानीत सैन्यस्य बहुशो वधः घातनं यवनेन्द्रस्य कुशस्थल्या निवेशनम् आदानं पारिजातस्य सुधर्मायाः सुरालयात् रुक्मिण्या हरणं युद्धे प्रमथ्य द्विशतो हरे हरस्य जृम्भणं युद्धे बाणस्य भुजकृन्तनं प्राग्ज्योतिषपतिं हत्वा कन्यानां हरणं चयेत् चैद्यपौण्ड्रकशाल्वानां दन्तवक्त्रस्य दुर्मतेः संवरो द्विविधः पीठो मुरः पञ्चजनादयः माहात्म्यं च वधस्तेषां वाराणस्याश्च दाहनं भारावतरणं भूमिर्निमित्तीकृत्य पाण्डवान् विप्रशापापदेशेन संहार स्वकुलस्य च उद्धवस्य च संवादो वासुदेवस्य चाद्भुतः यत्रात्मविद्या ह्यखिला प्रोक्ता धर्मविनिर्णयः ततो मर्त्यपरित्याग आत्मयोगानुभावतः योगलक्षणवृत्तिश्च कलौ नृणामुपप्लवः चतुर्विधश्च प्रलय उत्पत्तिस्त्रिविधा तथा देहत्यागश्च राजर्षेर्विष्णोरातस्य धीमतः शाखा प्रणयनं ऋषिर्मार्कण्डेयस्य सत्कथा महापुरुषविन्यास सूर्यस्य जगदात्मनः इति चोक्तं द्विजश्रेष्ठा यत्पृष्टोऽहमिहास्मि वः लीलावतारकर्माणि कीर्तितानि ह्यः सर्वशः पतितस्खलितश्चार्थः छुत्वा वा विवशो ब्रुवन् हरये नमयेत्युच्चैर्मुच्यते सर्वपातकात् संकीर्त्यमानो भगवानन्त श्रुत्वानुभावो व्यसनं हि पुंसां प्रविश्य चित्तं विधुनत्य शेषं यथा तमर्को भ्रमिवाति वातः मृषा गिरस्ता ह्यसतीरसत्कथा न कथ्यते येद् भगवानदोक्षजः तदेव सत्यं तदुहैव मङ्गलं तदेव पुण्यं भगवद्गुणोदयं तदेव रम्यं रुचिरं नवं नवं तदेव सस्वन्मनसो महोत्सवम् तदेव शोकार्णवशोषणं नृणां यदुत्तमश्लोकयशो निगीयते। आहा न तद्वचश्चित्रपदं हरिर्यशो जगत्पवित्रं प्रगृणीत कर्हिचित् तद्ध्वांसतीर्थं न तु हंससेवितं यत्राच्युतस्तत्र हि साधवो मलः सवाग्विसर्गो जनतागसंप्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि य शृण्वन्ति गायन्ति गृह्णन्ति साधव नैष्कर्म्यमप्येचितभाववर्जितं
न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वतभद्रमीश्वरे न ह्यर्पितं कर्म यदप्यनुत्तमम्। वाह, जय हो। यशः श्रियामेव परिश्रम प्रभो, यशः श्रियामेव परिश्रम परो, वर्णाश्रमाचार तपः श्रुतादिषु अविस्मृति श्रीधरपादपद्मयोर्गुणानुवाद श्रवणादिभिर्हरे। आहा, अविस्मृति कृष्णपदारविन्दयो क्षिणोत्य भद्राणि समं तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञान विरागयुक्तम्। वाह, जय हो। योऽयं द्विजाग्र्या बत भूरिभागा यस्सस्वदात्मन्यखिलात्मभूतं नारायणं देवमदेवमीश मजस्रभावा भजता विवेश्यः। अहं च संस्मारित आत्मतत्त्वं श्रुतं पुरा मे परमर्षिवक्त्रात् प्रायोपवेशे नृपते परीक्षितः सदसृषीणां महतां च शृण्वताम्। एतद्वः कथितं विप्रा कथनीयोरुकर्मणः माहात्म्यं वासुदेवस्य सर्वाशुभविनाशनम्। य एवं श्रावयन् नित्यं यामक्षेण मनन्निधि श्रद्धावान् योऽनुशृणुयात् पुनात्यात्मानमेव सः। अहः द्वादश्यामेकादश्यां वा शृण्वान्नायुष्यवान् भवेत् पठत्तेन स्नन् प्रयतस्ततो भवत्यपातकी। वाह। पुष्करे मथुरायां च द्वारवत्यां यतात्मवान् उपोष्य संहितामेतां पठित्वा मुच्यते भया। देवता मुनयः सिद्धा पितरो मनवो नृपः यच्छन्ति कामान् गृणतः शृण्वतो यस्य कीर्तनात्। ऋचो यजुंसि सामानि द्विजोदित्यानुबन्दिते ऋचो यजुंसि सामानि द्विजोदित्यानुबिन्दते मधुकुल्या घृतकुल्याः पयः कुल्यास्य तत्फलम् पुराण संहितामेतामदित्य प्रयतो द्विजः प्रोक्तं भगवता यत्तु तत्पदं परमं व्रजेत्। विप्रोदित्याप्नुयात् प्रज्ञां राजन्यो दधिमेखलां वैश्यो निधिपतित्वं च शूद्रशुद्धेत पातकान्। कलिमलसंहति कालनोऽखिलेशो हरिरितरत्र न गीयते ह्यभीक्ष्णम्। यह तु पुनर्भगवान् शेषमूर्ति परिपठितोऽनुपदं कथा प्रसङ्गै तमहमजमनन्तमात्मतत्त्वं जगदुदयस्थिति संयमात्मशक्तिं द्विपतिभिरजशक्रशङ्कराद्यैर्दुरवसित तव मच्युतं नतोऽस्मि। उपचित नवशक्तिभिः स्वात्म निपरचित स्थिरजङ्गमालयाय भगवत उपलब्धिमात्रधाम्ने सुरऋषभाय नमः सनातनाय। स्वसुखनिवृतचेतास्तद्व्युदास्तान्यभावो स्वसुखनिवृतचेतास्तद्व्युदस्तान्यभावो पेजितरुचिरलीला कृष्टसारस्तदीयम्।
वितनुत कृपया यस्तत्त्वदीपं पुराणं तमखिलब्रजनग्नं व्याससूनुं नतोऽस्मि। स्वसुखनिवृतचेतास्तद्विदस्तान्यभावो व्यजितरुचिरलीला कृष्टसारस्तदीयं वितनुत कृपया यस्तत्त्वदीपं पुराणं तमखिलब्रजनग्नं व्याससूनुं नतोऽस्मि। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुनुवन्ति दिव्यस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। पृष्ठे भ्राम्यतमन्दमन्दरगिरे ग्रावाग्रकण्डो येनान् निद्रालोकमठाकृतिर्भगवत श्वासानिलापान्तुवः। यत् संस्कारकलानुवर्तनवशात् बेलानिभेनाम्भसां यातायातमतन्द्रितं जलनिधिर्नाद्यापि विश्राम्यते। श्रीमद्भागवतं पुराणममलं यद्वैष्णवानां प्रियं यस्मिन् पारमहंसमेकममलं ज्ञानं परं गीयते। तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् विपठन् विचारणपरो भक्त्या विमोचन्नरः। कस्मै येन विभासितोऽयमतुलो ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवत्राताय कारुण्यत तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि सत्यं परं धीमहि। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः।